अथ प्रथमाष्टके सप्तमप्रश्नः प्रारम्भः। ॐ एतद्ब्राह्मणान्येव पञ्चहवीगुंषि अथेन्द्रायशुनासीरागपुरोडाशन्वादशकपालन्निर्वपति संवत्सरो वा इन्द्राशुनासीरः संवत्सरेणैवास्मा अन्दमवरुन्धे वायव्यं पयो भवति वायुर्वै वृष्ट्यैः प्रदापयिता स एवास्मै वृष्टिं प्रदापयति सौर्य एककपालो भवति सूर्येण वा अमुष्मिन् लोके वृष्टिर्धृता स एवास्मै वृष्टिर्निगच्छति द्वादशगवगुंसीरं दक्षिणासवृद्ध्यै देवासुराः संयत्ता आसन् ते देवा अग्निबब्रुवन् त्वया वीरेणासुरानभिभवामेति सोऽब्रवीत् त्रेधाहमात्मानं विकरिष्य इति स त्रेधात्मानं व्यकुरुत अग्निं तृतीयं रुद्रं तृतीयं वरुणं तृतीयं सोऽब्रवीत् क इदं तुरीयमिति अहमितीन्द्रोऽब्रवीत् सन्तु सृजावः इति तौ समसृजेताम् स इन्द्रस्तुरीयमभवत् यदिन्द्रस्तुरीयमभवत् तदिन्द्रतुरीयस्येहेन्द्रतुरीयत्वं ततो वै देवा व्यजगन्त यदिन्द्रतुरीयन्निरूप्यते विजित्यै वहिनी धेनुर्दक्षिणा यद्वहिनी तेनाज्ञेयी यद्गौः तेन रौद्री यद्धेनुः तेनैन्द्री यत्स्त्री सती दान्ता तेन वारुणी समृद्ध्यै प्रजापतिर्यज्ञमसृजत तगुं सृष्टगुं रक्षागस्य जिघागुं सन् स एताः प्रजापतिरात्मनो देवता निरभिमीत ताभिर्वै स दिग्भ्यो रक्षागुंसि प्राणुदता यत्पञ्चावत्तीयं जुहोति दिग्भ्य एव तद्यजमानो रक्षागुंसि प्रणुदते समूढगुं रक्षः सन्दग्धगुं रक्ष इत्याह रक्षागस्येव सन्दहति अग्नगे रक्षोघ्ने स्वाहेत्याह देवताभ्य एव विजिज्ञानाभ्यो भागधेयं करोति प्रष्टिवाही रथो दक्षिणा समृद्ध्यै इन्द्रो वृत्रगुं हत्वा असुरान् पराभाव्य नमुचिमासुरन्नालभत तगुं शच्या गृह्णात् तौ समलभेताम् सोऽस्मादभिषुनतरोऽभवत् सोऽब्रवीत् सन्धान्तु सन्दधावहै अथ त्वावस्रक्ष्यामि न मा शुष्केन नार्द्रेण हनः न दिवारनक्तमिति स केतवपां फेनमसिञ्चत् न वा एष शुष्को नार्द्रो व्युष्टासीत् अनुदितः सूर्यः न वा एतद्दिवाननक्तम् तस्यैतस्मिन् लोके अपां फेनेन शिर उदवर्तयत् तदेन वन्ववर्तत मित्रदृगिति स केतानपामार्गान जनयत् तान जुहोत् तैर्वै स रक्षागस्य पाहत यदपामार्गहोमो भवति रक्षसामपहत्यै एकोल्मुखेन गन्ति तद्धि रक्षसां भागधेयम् इमान् दिशं यन्ति एषा वै रक्षसां दिक् स्वायामेव दिशि रक्षागुंसि हन्ति स्वकृत इरिणे जुहोति प्रतरे वा एतद्वै रक्षसामायतनं स्व एवायतने रक्षागुंसि हन्ति पर्णमगेन स्रुवेण जुहोति ब्रह्म वै पर्णः ब्रह्मणैव रक्षागुंसि हन्ति देवस्य त्वा सवितुः प्रसव इत्याह सवितृप्रसूत एव रक्षागुंसि हन्ति हतगुं रक्षोऽवधिष्परक्ष इत्याह रक्षसागस्तृत्यै यद्वस्ते तद्दक्षिणा निरवत्यै अप्रतीक्षमायन्ति रक्षसामन्तर्हित्यै धात्रे पुरोडाशन्वादशकपालन्निर्वपति संवत्सरो वै धाता संवत्सरेणैवास्मै प्रजाः प्रजनयति अन्वेवास्मा अनुमतिर्मन्यते राते राका प्रसिनीवाली जनयति प्रजास्वेव प्रजातासु कुक्वा वाचं दधाति मिथुनो गावो दक्षिणा समृद्ध्यै आज्ञा वैष्णवमेकादशकपालन्निर्वपति ऐन्द्रा वैष्णवमेकादशकपालं वैष्णवन्त्रिकपालं वीर्यं वा अग्निः। वीर्यमिन्द्रः वीर्यं विष्णुः प्रजा एव प्रजाता वीर्येः प्रतिष्ठापयति तस्मात् प्रजा वीर्यावतीः वामनऋषभो वही दक्षिणा यद्वहि तेनाग्नेयः यदृषभः तेनैन्द्रः यद्वामनः तेन वैष्णवस्तमृद्ध्यै अग्नीशोमीयमेकादशकपालं निर्वपति इन्द्रासोमीयमेकादशकपालं सौम्यञ्चरुं सोमो वैरेतोधाः अग्निः प्रजानां प्रजनयिता वृद्धानामिन्द्रः प्रजापयिता सोम एवास्मै रेतो दधाति अग्निः प्रजां प्रजनयति वृद्धामिन्द्रः प्रगच्छति बभ्रुर्दक्षिणा समृद्ध्यै सोमापौष्णं चरुन्निर्वपति ऐन्द्रापौष्णं चरुं सोमो वैरेतोधाः पूषा पशूनां प्रजनयिता वृद्धानामिन्द्रः प्रतापहिता सोम एवास्मै रेतो दधाति पूषा पशून् प्रजनयति वृद्धानिन्द्रः प्रगच्छति पौष्णश्चरुर्भवति इयं वै पूषा अस्यामेव प्रतितिष्ठति श्यामो दक्षिणा समृद्ध्यै बहु वै पुरुषो मेध्यमुपगच्छति वैश्वानरन् निर्वपति संवत्सरो वा अग्निर्वैश्वानरः संवत्सरेणैवैनग्स्पदयति हिरण्यं दक्षिणा पवित्रं वै हिरण्यं पुनात्येवैनम् बहु वैराजन्यो नृतं करोति उपजाम्यै हरते जिनाति ब्राह्मणं वदत्यनृतम् अनृते खलु वै क्रियमाणे वरुणो गृह्णाति वारुणङ्गवमगञ्चरुन्निर्वपति वरुणपाशादेवैनं मुञ्चति अश्वो दक्षिणा वारुणो हि देवतयाश्वः समृद्ध्यै रत्रिणामेतानि हवीगुंषि भवन्ति एते वै राष्ट्रस्य प्रदातारः एते पादातारः य एव राष्ट्रस्य प्रदातारः एपादातारः त एवास्मै राष्ट्रं प्रगच्छन्ति राष्ट्रमेव भवति यत्समाहृत्य निर्वपेत् अरत्निनः स्युः यथा यथन्निर्वपति रत्नित्वाय यत्सद्यो निर्वपेत् यावतीमेकेन हविषा शिशपवरुन्धे तावतीमवरुन्धीत अन्वहन्निर्वपति भूयसीमेवाशिशपवरुन्धे भूयसो यज्ञक्रतूनुपैति बार्हस्पत्यञ्चरुन्निर्वपति ब्रह्मणो गृहे मुखत एवास्मै ब्रह्म सगृह्यति अथो ब्रह्मन्नेव क्षत्रपन्वारम्भयति इति पृष्ठो दक्षिणा समृद्ध्यै ऐन्द्रमेकादशकपालकुं राजन्यस्य गृहे इन्द्रियमेवावरुन्धे ऋषभो दक्षिणा समृद्ध्यै आदित्यञ्चरुं महिष्यै गृहे इयं वा अदितिः अस्यामेव प्रतितिष्ठति धेनुर्दक्षिणा समृद्ध्यै भगागचरुं भावातायै गृहे भगमेवास्मिन् दधाति विचित्तगर्भापष्ठौ हि दक्षिणा समृद्ध्यै नैरृतञ्चरुं परिवृत्यै गृहे कृष्णानां व्रीहीणान्नखनिर्भिन्नं पाप्मानमेव निरृतिन्निरवधयते कृष्णाकूटा दक्षिणा समृद्ध्यै आग्नेयमष्टाकपालकुं सेनान्यो गृहे सेनामेवास्य सगृह्यति हिरण्यं दक्षिणा समृद्ध्यै वारुणं दशकपालकुं सूतस्य गृहे वरुणसवमेवावरुन्धे महानिरष्टो दक्षिणा समृद्ध्यै मारुतकुं सप्तकपालं ग्रामन्यो गृहे अन्नं वै मरुतः अन्नमेवावरुन्धे पृश्निर्दक्षिणा समृद्ध्यै सावित्रं द्वादशकपालं चतुर्गृहे प्रसूत्यै उपध्वस्तो दक्षिणा समृद्ध्यै आश्विनं द्विकपालकुं सङ्ग्रहेतुर्गृहे अश्विनो वै देवानां भिषजौ ताभ्यामेवास्मै भेषजं करोति सवात्यौ दक्षिणा समृद्ध्यै पौष्णं चरुं भागदुघस्य गृहे अन्नं वै पूषा अन्नमेवावरुन्धे श्यामो दक्षिणा समृद्ध्यै रौद्रङ्गावेधकं चरुमक्षावापस्य गृहे अन्तत एव रुद्रं निरवधयते शबल उद्वारो दक्षिणा समृद्ध्यै द्वादशैतानि हवीगुंषि भवन्ति द्वादशमासाः संवत्सरः संवत्सरेणैवास्मै राष्ट्रमवरुन्धे राष्ट्रमेव भवति यन्न प्रतिनिर्वपेत् रत्रिण आशिषो वरुन्धैरन् प्रतिनिर्वपति इन्द्राय सूत्राम्ने पुरोडाशमेकादशकपालम् इन्द्रायागुं होमुचे। आशिष एवावरुन्धे। अयन्नो राजा वृत्रः राजा भूत्वा वृत्रं वध्यादित्याह। आशिषमेवैतामाशास्ते। मैत्राबार्हस्पत्यं भवति। श्वेतायैः श्वेतवत्सायै दुग्धे बार्हस्पत्ये मैत्रमपि दधाति। ब्रह्म चैवास्मै क्षत्रं च समीची दधाति। अथो ब्रह्मन्नेव क्षत्रं प्रतिष्ठापयति। बार्हस्पत्येन पूर्वेण प्रचरति। मुखत एवास्मै ब्रह्म सगृह्यति। अथो ब्रह्मन्नेव क्षत्रमन्वारम्भयति। स्वयं कृता वेदिर्भवति। स्वयं दिनं बर्हिः। स्वयं कृत इद्मः। अनभिजितस्याभिजित्यै। तस्माद्राज्ञामरण्यमभिजितम्। सैव श्वेता श्वेतवत्सा दक्षिणा समृद्ध्यै। देवसुवामेतानि हवीगुंषि भवन्ति। एतावन्तो वै देवानागुं सवाः। त एवास्मै सवान् प्रगच्छन्ति। त एनगुं सुवन्ते। अग्निरेवैनं गृहपतीनागुं सुवते। सोमो वनस्पतीनां रुद्रः पशूनां बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानां मित्रः सत्यानां वरुणो धर्मपतीनाम् एतदेव सर्वं भवति। सविता त्वाः प्रसवानागुं सुवतामिति हस्तं गृह्णाति प्रसूत्यै। एते वा देवसुवस्थेत्याह। यथा यजुरेवैतत्। महते क्षत्राय महत आधिपत्याय महते जानराध्यायेत्याह। आशिषमेवैतामाशास्ते। एष वो भरता राजा सोमोऽस्माकं ब्राह्मणानागुं राजेत्याह। तस्मात् सोमराजानो ब्राह्मणाः प्रतित्यन्नाम राज्यमधागीत्याह। राज्यमेवास्मिन् प्रतिदधाति। स्वान्तनुवं वरुणो अशिश्रेदित्याह। वरुणसवमेवावरुन्धे। शुचेर्मित्रस्य व्रत्या अभूमेत्याह। शुचिमेवैनं व्रत्यं करोति। अमन्महि महत ऋतस्य नामेत्याह। मनुत एवैनं सर्वे व्राता वरुणस्याभूवन्नित्याह। सर्वव्रातमेवैनं करोति। विमित्र एवैररातिमतारीदित्याह। अरातिमेवैनं तारयति। असूषुदन्तयज्ञिका ऋतेनेत्याह। स्वतगत्येवैनं व्युत्तृतो जरिमानन्न आनडित्याह। आयुरेवास्मिन् दधाति। द्वाभ्यां विमृष्टे द्विपाद्यजपालः प्रतिष्ठित्यै। अग्निशोमीयस्य चैकादशकपालस्य देवसुवाञ्च हविषामग्नगेः स्विष्टकृते समवद्यति। देवताभिरेवैनमुभगतः परिगृह्णाति। विष्णुक्रमान् क्रमते। विष्णुरेव भूत्वेमान् लोकानभिजयति। अर्थे तस्थेति जुहोति। आहुत्यैवैना निष्क्रीय गृह्णाति। अथो हविष्कृतानामेवाभिघृतानां गृह्णाति। वहन्तीनां गृह्णाति। एता वा अपाकुं राष्ट्रं राष्ट्रमेवास्मै गृह्णाति। अथो श्रियमेवैनमभिवहन्ति। अपां पतिरसीत्याह। मिथुनमेवाकः वृषास्योर्मिरित्याह। ऊर्मिमन्तमेवैनं करोति। वृषसेनोऽसीत्याह। सेनामेवास्य सगृह्यति। प्रदक्षितस्थेत्याह। एता वा अपां विषः विषमेवास्मै पर्यूहति। मरुतामोजस्थेत्याह। अन्नं वै मरुतः अन्नमेवावरुन्धे। सूर्यवर्चसस्थेत्याह। राष्ट्रमेव वर्चस्व्यकः। सूर्यत्वचसस्थेत्याह। सत्यं वा एतत् यद्वर्षति अनृतं यदातपति वर्षति। सत्यानृते एवावरुन्धे। नैनगुं सत्यानृते उदिते हिग्गस्तः। य एवं वेद मान्दास्थेत्याह। राष्ट्रमेव ब्रह्मवर्चस्यकः। वाशास्थेत्याह। राष्ट्रमेव वश्यकः। शक्वरीस्थेत्याह। पशवो वै शक्वरीः। पशूनेवावरुन्धे। विश्वभृतस्थेत्याह। राष्ट्रमेव पयस्व्यकः। जनभृतस्थेत्याह। राष्ट्रमेवेन्द्रियाव्यकः। अग्नेस्तेजस्यास्थेत्याह। राष्ट्रमेव तेजस्व्यकः। अपामोषधीनागुं रसस्थेत्याह। राष्ट्रमेव मधव्यमकः। सारस्वतं ग्रहं गृह्णाति। एषा वा अपां पृष्ठम्। यत्सरस्वती पृष्ठमेवैनगुं समानानाहां करोति षोडशभिर्गृह्णाति षोडशकलो वै पुरुषः यावानेव पुरुषः तस्मिन् वीर्यं दधाति षोडशभिर्जुहोति षोडशभिर्गृह्णाति द्वात्रिपुंशत्सम्पद्यन्ते द्वात्रिपुंशदक्षरादुष्टुक् वागनुष्टुप् सर्वाणि छन्दागुंसि वाचैवैनगुं सर्वेभिश्छन्दोभिरभिषिञ्चति देवीरापस्तं मधुमतीर्मधुमतीभिः सृज्यध्वमित्याह ब्रह्मणैवैनाः सगुं सृजति अनाधिष्टास्सीदतेत्याह ब्रह्मणैवैनाः साधयति अन्तराहोतुश्चधिष्णिकं ब्राह्मणाच्छगुंसिनश्च साधयति आग्नेयो वै होता ऐन्द्रो ब्राह्मणाच्छगुंसि तेजसा चैवेन्द्रियेण चोभगतो राष्ट्रं परिगृह्णाति हिरण्येनोत्पुनाति आहुत्यैः पवित्राभ्यामुत्पुनन्ति व्यावृत्यै शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति अनिभृष्टमसीत्याह अनिभृष्टगृह्येतत् वाचो बन्धुरित्याह वाचो ह्येष बन्धुः तपोजा इत्याह तपोजा ह्येतत् सोमस्य दात्रमसीत्याह सोमस्य ह्येतद्दात्रम् शुक्रावः शुक्रेणोत्पुनामीत्याह शुक्राह्यापः शुक्रगुं हिरण्यम् चन्द्राश्चन्द्रेणेत्याह चन्द्राह्यापः चन्द्रगुं हिरण्यम् अमृता अमृतेनेत्याह अमृताह्यापः अमृतगुं हिरण्यम् स्वाहा राजसूयायेत्याह राजसूयाय ह्येना उत्पुनाति सधमादोऽर्जुम्निरीरोर्ज एतागति वारुण्यर्चा गृह्णाति वरुणसवमेवावरुन्धे एकया गृह्णाति एकथैव गजमाने वीर्यं दधाति क्षत्रस्योल्बमसि क्षत्रस्य योनिरसीति तार्प्यञ्चोष्णीशं च प्रगच्छति स योनित्वाय एकशतेन दर्भपुञ्जीलैः पवयति शतागुर्वै पुरुषः शतवीर्यः आत्मैकशतः यावानेव पुरुषः तस्मिन् वीर्यं दधाति दध्याशयति इन्द्रियमेवावरुन्धे उदुम्बरमाशयति अन्नाद्यस्यावरुद्ध्यै शष्पाहान्याशयति सुराबलिमेवैनं करोति आविद एता भवन्ति आविदमेवैनं गमयन्ति अग्निरेवैडङ्गार्हपत्येनावति इन्द्रगिन्द्रियेण पूषा पशुभिः मित्रावरुणौ प्राणापानाभ्याम् इन्द्रो वृत्रागवज्रमुदयच्छत् स दिवमलिखत् सोऽर्यं नः पन्था अभवत् स आविन्नेद्या वा पृथिवी धृतव्रते गितिद्या वा पृथिवी उपाधावत् स आभ्यामेव प्रसूत इन्द्रो वृत्रागवज्रं प्राहरत् आविन्नेद्या वा पृथिवी धृतव्रते इति गताः आभ्यामेव प्रसूतो गजपानो वज्रं भ्रातृव्याय प्रहरति आविन्ना देव्यजतिर्विश्वरूपीत्याह इयं वै देव्यजतिर्विश्वरूपी अस्यामेव प्रतितिष्ठति आविण्डोयमसावामुष्यायनोऽस्यां विश्यस्मिन् राष्ट्र इत्याह विषैवैनगुं राष्ट्रेण समर्थयति महते क्षत्राय महत आधिपत्याय महते जानराज्यायेत्याह आशिषमेवैतामाशास्ते एष वो भरता राजा सोमोऽस्माकं ब्राह्मणानागुं राजेत्याह तस्मात् सोमराजानो ब्राह्मणाः इन्द्रस्य वज्रोऽसि वार्त्रघ्न इति धनुः प्रयच्छति विजित्यै शत्रुबाधनास्थेतीषून् शत्रूनेवास्य बाधन्ते पातमा प्रत्यञ्चं पातमा तिर्यञ्च मन्वञ्चं मा पातेत्याह तिस्रो वैशरव्याः प्रतीचेतिरश्च्यनूची ताभ्य एवैनं पान्ति दिग्भ्यो वा पातेत्याह दिग्भ्य एवैनं पान्ति विश्वाभ्यो वा राष्ट्राभ्यः पातेत्याह अपरिमिता देवैनं पान्ति हिरण्यवर्णावुषसां विरोक इति त्रिष्टुभा बाहू उद्गृह्णाति इन्द्रियं वै वीर्यं त्रिष्टुक् इन्द्रियमेव वीर्यमुपरिष्टादात्मन्धत्ते दिशो व्यास्थापयति दिशामभिजित्यै यदनुप्रक्रामेत् अभिदिशो जयेत् उत्तुमाहाद्येत् मनसानुप्रक्रामति अभिदिशो जयति। नोन्माहाद्यति समिधपा तिष्ठेत्याह तेज एवावरुन्धे उग्रामा तिष्ठेत्याह इन्द्रियमेवावरुन्धे विराजमा तिष्ठेत्याह अन्नाद्यमेवावरुन्धे उदीचैवा तिष्ठेत्याह पशूनेवावरुन्धे ऊर्ध्वामा तिष्ठेत्याह स्वर्गमेव लोकमभिजयति अनूज्जिहीते स्वर्गस्य लोकस्य समष्ट्यै मारुत एष भवति अन्नं वै मरुतः अन्नमेवावरुन्धे एकविंशतिकपालो भवति प्रतिष्ठित्यै योरन्येऽनुवाक्यो गणः तं मध्यत उपदधाति ग्राम्यैरेव पशुभिरारण्यान् पशून् परिगृह्णाति तस्मात् ग्राम्यैः पशुभिरारण्याः पशवः परिगृहीताः पृथिर्वैन्यः अभ्यषिच्यत स राष्ट्रन्नाभवत् स केतानि पार्थान्यपश्यत् तान्यजुहोत् तैर्वै स राष्ट्रमभवत् यत्पार्थानि जुहोति राष्ट्रमेव भवति बार्हस्पत्यं पूर्वेषामुत्तमं भवति ऐन्द्रमुत्तरेषां प्रथमं ब्रह्म चैवास्मै क्षत्रं च समीची दधाति। अथो ब्रह्मन्नेव क्षत्रं प्रतिष्ठापयति षट्पुरस्तादभिषेकस्य जुहोति षडुपरिष्टात् 12 सम्पद्यन्ते 12 मासाः संवत्सरः संवत्सरः खलु वै देवानां पूः देवानामेव पुरं मध्यतो व्यवसर्पति तस्य न कुतश्चनोपाः व्याधो भवति भूतानामवेष्टीर्जुहोति अत्रात्र वै मृत्युर्जायते यत्र यत्रैव मृत्युर्जायते तत एवैनमवयजते तस्माद्राजसूयेने जानः सर्वमायुरेति सर्वे ह्यस्य मृत्यवो वेष्टाः तस्माद्राजसूयेने जानो नाभिचरित वै प्रत्यगेनमभिचारस्तृणुते सोमस्य त्विषिरसि तवेव मे त्विषिर्भूयादिति शार्दूलचर्मोपस्तृणाति यैव सोमे त्विषिः या शार्दूले तामेवावरुन्धे मृत्योर्वा एष वर्णः यच्छार्दूलः अमृतगुं हिरण्यम् अमृतमसि मृत्योर्मा पाहीति हिरण्यमुपास्यति अमृतमेव मृत्योरन्तर्धत्ते शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति दिद्योन्मा पाहीत्युपरिष्टादधिनिदधाति उभयत एवास्मै शर्म दधाति अवेहेष्टादन्दशूका इति क्लीबगुंसीसेन विद्यते दन्दशूकानेवावगजते तस्मात् क्लीबन्दन्दशूकादगुंशुकाः निरस्तन्नमुचेश्चिरगिति लोहिताय सन्निरस्यति पाप्मानमेव नमुचिन्निरवधयते प्राणा आत्मनः पूर्वेऽभिषिच्या इत्याहुः सोमो राजा वरुणः देवाधर्मसुवश्चगे ते ते वाचगुं सुवन्तां ते ते प्राणगुं सुवन्तामित्याह प्राणानेवात्मनः पूर्वानभिषिञ्चति यद्ब्रूयात् अग्नेस्त्वा तेजसाभिषिञ्चामीति तेजस्व्येव स्यात् दुश्चर्मा तु भवेत् सोमस्य त्वा द्युम्नेनाभिषिञ्चामीत्याह सौम्यो वै देवतया पुरुषः स्वयेवैनं देवतयाभिषिञ्चति अग्नेस्तेजसेत्याह तेज एवास्मिन् दधाति सूर्यस्य वर्चसेत्याह वर्च एवास्मिन् दधाति इन्द्रस्येन्द्रियेणेत्याह इन्द्रियमेवास्मिन् दधाति मित्रावरुणयोर्वीर्येणेत्याह वीर्यमेवास्मिन् दधाति मरुतामोजसेत्याह ओज एवास्मिन् दधाति क्षत्राणां क्षत्रपतिरसीत्याह क्षत्राणामेवैनं क्षत्रपतिं करोति अतिदिवस्पाहीत्याह अत्यन्यान् पाहीति वा वै तदाह समापवृत्रन्नधराकुतीचैरित्याह राष्ट्रमेवास्मिन् ध्रुवमकः उच्छेषणेन जुहोति उच्छेषणभागो वै रुद्रः भागधेयेनैव रुद्रं निरवधयते उदङ्परेत्याग्नीहीत्रे जुहोति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निरवधयते रुद्रगत्ते क्रकीपरन्नामेत्याह। यद्वा अस्त्यक्रगीपरन्नाम तेन वा एष हिनस्ति यगुं हिनस्ति तेनैवैनगुं सह शमयति तस्मै हुतमसि यमेष्टमसीत्याह यमा देवास्य मृत्युमवगजते प्रजापतेन त्वदेतान्यन्य इति तस्यै गृहे जुहुयात् यां कामकेतराष्ट्रमस्यै प्रजा स्यादिति राष्ट्रमेवास्यैः प्रजा भवति पर्णवकेनाध्वर्युरभिषिञ्चति ब्रह्मवर्चसमेवास्मिन् विषं दधाति औदुम्बरेण राजन्यः ऊर्जमेवास्मिन्नन्नाद्यं दधाति आश्वत्थेन वैश्यः विषमेवास्मिन् पुष्टिं दधाति नैयग्रोधेन जन्यः मित्राण्येवास्मै कल्पयति। अथो प्रतिष्ठित्यै इन्द्रस्य वज्रोऽसि वार्त्रघ्न इति रथमुपावहरति विजित्यै मित्रावरुणयोस्त्वा प्रशास्त्रोः प्रशिशायुनज्मीत्याह ब्रह्मणैवैनं देवताभ्यां युनक्ति प्रष्टिवाहिनं युनक्ति प्रष्टिवाही वै देवरथः देवरथमेवास्मै युनक्ति त्रयोऽश्वा भवन्ति रथश्चतुर्थः द्वौ सव्येष्ठसारथी षट्सम्पद्यन्ते षड्वा ऋतवः ऋतुभिरेवैनं युनक्ति विष्णुक्रमान् क्रपते विष्णुरेव भूत्वेमान् लोकानभिजयति यः क्षत्रियः प्रतिहितः सोऽन्वारभते राष्ट्रमेव भवति तृष्टुभान्वारभते इन्द्रियं वै तृष्टुक् इन्द्रियमेव गजपाने दधाति मरुतां प्रसवे जेषमित्याह मरुद्भिरेव प्रसूत उज्जयति आप्तं मन इत्याह यदेव मनसैप्सीत् तदापते राजन्यं जिनाति अनाहाक्रान्त एवाक्रमते विवा एष इन्द्रियेण वीर्येणर्ध्यते यो राजन्यं जिनाति समहमिन्द्रियेण वीर्येणेत्याह इन्द्रियमेव वीर्यमात्मन् धत्ते पशूनां मन्युरसितवेव मे मन्युर्भूयादिति वाराही उपानः उपमुञ्चते पशूनां वा एष मन्युः यद्वराहः तेनैव पशूनां मन्युमात्मन् धत्ते अभिवा इयगुं सुषुवाणं कामयते तस्येश्वरेन्द्रियं वीर्यमादातोः वाराही उपानः उपमुञ्चते अस्या एवान्तर्धत्ते इन्द्रियस्य वीर्यस्यानाहात्यै नमो मात्रे पृथिव्या इत्याह गुंसायै इगदस्यायुरस्यागुर्मेधेहीत्याह आयुरेवात्मन् धत्ते ऊर्गस्यूर्जं मेधेहीत्याह ऊर्जमेवात्मन् धत्ते इन्द्रसि वर्चोऽसि वर्चो मयिधेहीत्याह वर्च एवात्मन् धत्ते एकधा ब्रह्मण उपहरति एकथैव गजपान आयुरोर्जं वर्चो दधाति रथविमोचनीया जुहोति प्रतिष्ठित्यै त्रयोऽश्वा भवन्ति रथश्चतुर्थः तस्माच्चतुर्जुहोति यदुभौ सहावतिष्ठेताम् समानं लोकमिजाताम् सह सङ्ग्रहीत्रा रथवाहने रथमादधाति सुवर्गादेवैनं लोकादन्तर्दधाति अगुंसशुचिषदित्या दधाति ब्रह्मणैवैनमुपावहरति ब्रह्मणा दधाति अतिच्छन्दसा दधाति अतिच्छन्दा वै सर्वाणि छन्दागुंसि सर्वेभिरेवैनं छन्दोभिरादधाति वर्ष्म वा एषा छन्दसां यदतिच्छन्दाः यदतिच्छन्दसा दधाति वर्ष्मैवैनगुं समानानां करोति मित्रोऽसि वरुणोऽसीत्याह मैत्रं वा अहः वारुणी रात्रिः अहोरात्राभ्यामेवैनमुपावहरति मित्रोऽसि वरुणोऽसीत्याह मैत्रो वै दक्षिणः वारुणः सव्यः वैश्वदेव्या भिक्षा स्वमेवैनोभागधेयमुपावहरति समहं विश्वैर्देवैरित्याह वैश्वदेव्यो वै प्रजाः ता एवाद्याः कुरुते क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसीत्यथैवासभास्तृणाति सको नित्वाय स्योनामासीद सुषदामासीदेत्याह यथा गजुरेवैतत् मा त्वा हिगुंसीन्मा वा हिगुंसीदित्याह हिगुंसायै निशसादधृतव्रतो वरुणः पस्त्यास्वासाम्राज्याय सुक्रतुरित्याह। साम्राज्यमेवैनगुं सुक्रतुं करोति। ब्रह्मा त्वगुं राजन् ब्रह्मासि सवितासि सत्यसव इत्याह सवितारमेवैनगुं सत्यसवं करोति। ब्रह्मा त्वगुं राजन् ब्रह्मासीन्द्रोऽसि सत्यौजा इत्याह इन्द्रमेवैनगुं सत्यौजसं करोति। ब्रह्मा त्वगुं राजन् ब्रह्मासि मित्रोऽसि सुषेव इत्याह मित्रमेवैनगुं सुषेवं करोति। ब्रह्मा त्वगुं राजन् ब्रह्मासि वरुणोऽसि सत्यधर्मेत्याह वरुणमेवैनगुं सत्यधर्मानं करोति। सवितासि सत्यसव इत्याह गायत्रीमेवैतेनाभिव्याहरति। इन्द्रोऽसि सत्यौजा इत्याह तृष्टुभमेवैतेनाभिव्याहरति। मित्रोऽसि सुषेव इत्याह जगतीमेवैतेनाभिव्याहरति। सत्यमेता देवताः सत्यमेतानि छन्दागुंसि सत्यमेवावरुन्धे। वरुणोऽसि सत्यधर्मेत्याह अनुष्टुभमेवैतेनाभिव्याहरति। सत्यानृते वा अनुष्टुप् सत्यानृते वरुणः सत्यानृते एवावरुन्धे। नैनगुं सत्यानृते उदिते हिग्गस्तः य एवं वेद इन्द्रस्य वज्रोऽसि वार्त्रघ्न इति स्फ्यं प्रगच्छति। वज्रो वै स्फ्यः वज्रेणैवास्मा अवरपरगुं रन्धयति। एवगुं हि तच्छ्रेयः यदस्मा एतेरध्येयुः दिशोऽभ्ययगुं राजा भूदिति पञ्चाक्षान् प्रगच्छति। एते वै सर्वे याः अपराजायनमेवैनं करोति। ओदनमुद्ब्रुवते परमेष्ठी वा एषः यदोदनः परमामेवैनग्श्रियं गमयति। सोऽश्लोका सोमाङ्गाला सत्यराजा नित्याः आशिषमेवैतामाशास्ते शौनश्शेपमाख्यापयते। वरुणपाशादेवैनं मुञ्चति। परशतं भवति। शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति। मारुतस्य चैकविपुंशतिकपालस्य वैश्वदेव्यै चामिक्षाया अग्नयेः स्विष्टकृते समवद्यति। देवताभिरेवैनमुभगतः परिगृह्णाति। अपान्नप्त्रे स्वाहोर्जो नप्त्रे स्वाहाग्नये गृहपतये स्वाहेति तिस्र आहुतीर्जुहोति। त्रय इमे लोकाः एष्वेव लोकेषु प्रतितिष्ठति। हरिः ॐ इति प्रथमाष्टके सप्तमः प्रश्नः समाप्तः।